नमः सर्वेभ्यः। अत्र महाभारतस्य शान्तिपर्वणः 92-शततमेऽध्याये तृतीये भागे अत्र भवन्तः इतः पूर्वं यत् पठितवन्तः तदस्ति। राजा इक्ष्वाकुः ब्राह्मणस्य जपस्य फलमिच्छति, ब्राह्मणश्च तस्मै ददाति। अनन्तरं ब्राह्मणः सत्यस्य महिमानं ख्यापयन् वदति यत् सर्वं सत्ये प्रतिष्ठितम् इति। तदनन्तरं स्वर्गेण ब्राह्मणराज्ञयोः विवादः समापितः। ब्राह्मणः किमपि ग्रहीतुं नोत्सहते। तदनन्तरं तत्र विकृतनामकौ द्वौ पुरुषौ समागच्छतः। अस्मिन् अन्तिमे भागे वयं तयोरेव संवादं पठिष्यामः। अद्य अत्र अस्माकं ये पठनीयाः बिन्दवः सन्ति ते सन्ति विकृतविरूपसंवादः, विरूपस्य प्रतिदानं, ब्राह्मणस्य पुनः कथनं, ब्राह्मणस्य शापः, जप्यस्य फलदानं, राज्ञः परीक्षा, जापकानां गतिः, जापकस्य ब्रह्मलोकगमनं चेति। विकृतविरूपविवादः। अत्रान्तरे विकृतविरूपनामकौ द्वौ पुरुषौ ब्राह्मणराज्ञयोः समीपे समुपस्थितौ। तौ परस्परं विवादं कुरुतः। एकः वदति अहं भवतः धनम् इत्युक्ते ऋणं धारयामि, स्वीकृतवान् अस्मि इति। परन्तु अपरो वदति न त्वं मे ऋणं धारयसि इति। एवं प्रकारेण तौ पुरुषौ परस्परम् आरोपप्रत्यारोपं प्रदर्शयतः। यथा न मे धारयसीत्येको धारयामीति चापरः, इहास्ति नौ विवादोऽयम् अयं राजानुशासकः। एवं प्रकारेण न मे धारयसि इति एकः, भवान् मम धनं न धारयसि, धारयामीति च अपरः। अपरः वदति नहीं अहं भवतः धनं तु धारयामि, अर्थात भवतः धनम् अहं स्वीकृतवान् अस्मि ऋणरूपेण। एवं इह अस्ति नौ विवादः। नौ आवयोः इह एषः विवादः अस्ति। अत्र अयम् इक्ष्वाकु नामकः यः राजा समुपस्थितः अस्ति सः अस्माकं विवादं समापयिष्यति, सः एव अस्माकम् अनुशासकः इति। सत्यं ब्रवीम्यहम् इदं न मे धारयते भवान्, अनृतं वदसीह त्वं ऋणं ते धारयाम्यहम्। सत्यं ब्रवीमि, अहं सत्यं वदामि, इदम् अहं भवान् मम धनं न धारयते इति। भवान् मत्पक्षतः धनं न स्वीकृतवान्। परन्तु द्वितीयः वदति अनृतं वदसि, भवान् असत्यं वदति, मिथ्याभाषणं करोति। त्वम् अहं तु भवतः धनं स्वीकृतवान् अस्मि, भवतः तव ऋणं धारयामि इति। एवं प्रकारेण विकृतनामकयोः द्वयोः पुरुषयोः विवादः। तो तत्र तौ वदतः परीक्षितां यथा स्याव नावमिह विगर्हितौ। हे राजन्, भवान् एव इदानीम् आवयोः परीक्षां करोतु इति, येन आवाम् इह न विगर्हितौ स्याव। येन आवयोः विगर्हणं न स्यात्, तथा भवान् इदानीम् आवयोः परीक्षणं करोतु। तदा विरूप उवाच धारयामि नरव्याघ्र विकृतस्येह गोः फलं, ददतश्च न गृह्णामि विकृतो मे महीपते। हे राजन्, अहं विकृतस्य गोः फलं धारयामि। नरव्याघ्र अर्थात नरेषु यः व्याघ्रः अस्ति, यथा व्याघ्रः अरण्यस्य राजा भवति, सर्वेषां पशूनां राजा वनराजः इति उच्यते, तथैव पुरुषाणां यः राजा सः नरव्याघ्रः इति राज्ञः कृते एव अयं शब्दः भगवता वेदव्यासेन प्रयुक्तः वर्तते।
तो एषः विकृतस्य अहं विकृतस्य गोः धेनोः यत् दानस्य फलम् अस्ति तद् अहं धारयामि, किन्तु एषः ददतः न गृह्णाति, अहम् एतस्मै दातुम् इच्छामि, किन्तु एषः विकृतो मे महीपते, एषः विकृतः मत् किमपि न गृह्णाति न स्वीकरोति इति भावः। अनन्तरं विकृत उवाच न मे धारयते किञ्चित् विरूपोऽयं नराधिप। विरूपः मम किञ्चिदपि न धारयते, एषः न स्वीकृतवान् अस्ति मत्तः किमपि इति सः वदति। हे नराधिप, एषः मत् किमपि न स्वीकृतवान्। एतौ तु केवलं राज्ञः परीक्षां कर्तुमेव तत्र प्रकटितौ, मिथ्याभासेन हेलया परस्परम् आरोपं प्रत्यारोपं च प्रदर्शयतः। वस्तुतः भीमयुधिष्ठिर संवादे एतस्य अत्र कथनस्य अभिप्रायः एषः अस्ति यत् राज्ञः पार्श्वे कदाचित् एतादृशजनाः अपि समायान्ति चेत् राजा तेषां भाषणं निशम्य क्रुद्धः न भवेत् इति भावः। विरूप उवाच राजोवाच विरूप किं धारयते भवानस्य वदस्व मे। हे विरूप, किं भवान् एतस्य स्वीकृतवान् अस्ति धनम् अथवा गोः फलं? तो विरूपो वदति यत् हे राजन् शृणु, मया विकृतस्य किं धार्यते, अहम् एतस्य किं स्वीकृतवान् अस्मि, भवान् शृणोतु। अनेन धर्म प्राप्त्यर्थं शुभा दत्ता पुरा नघ धेनुर्विप्राय राजर्षे तपः स्वाध्याय शालिने। हे राजन, अनेन धर्म प्राप्त्यर्थं तपः स्वाध्याय शालिने विप्राय शुभा धेनुः प्रदत्ता पूर्वम। हे राजन, एषः स्वस्य धर्म प्राप्त्यर्थम एकस्मै तपः स्वाध्याय, यह ब्राह्मणः तपः करोति स्वाध्यायं करोति, तादृशाय ब्राह्मणाय धेनुं दत्तवान् आसीत्। तस्याश्चायं मया राजन् फलमभ्येत्य याचितः। तो तस्याः धेनोः दानेन यत् फलं तेन विरूपेण प्राप्तं विकृतेन प्राप्तं तद्मया याचितः, तद्मया याचितः। तो विकृतेन च मे दत्तं, विकृतः मह्यं तत्फलं सर्वं दत्तवान् अविशुद्धान्तरात्मना, विशुद्ध अंतरात्मना दत्तवान्। अन्तःकरणे किमपि तादृशं न आसीत्, अहं न ददामि इति एतादृश भावः। सः विशुद्ध अंतरात्मना मह्यं तस्याः धेनोः दानेन यत् फलं प्राप्तं तद् दत्तवान्। वयं तत्र लौकिकमन्त्रेष्वपि उच्चारयामः पूजाकालेषु, यत् फलं कपिलादाने कार्तिक्यां ज्येष्ठपुष्करे तत्फलं पाण्डवश्रेष्ठ, एवं प्रकारेण विप्राणां पादशोधने इत्यादि इत्यादि। तो कपिलादानेन कपिला एकस्याः धेनोः नाम अस्ति, तो एवं प्रकारेण एषः अत्र धेनुप्रसङ्गः आसीत्, अतः मया श्लोकोऽयं समुच्चारितः। विरूपस्य प्रत्यर्पणं। विरूपः वदति विरूपो विकृतस्य एकस्याः धेनोः दानफलस्य प्रतिग्रहरूपेण द्वयोः धेनोः दानस्य फलं दातुम् इच्छति तद्वर्णितं वर्तते। गावो हि कपिले क्रीत्वा वत्सले बहुदोहने ते चौंछवृत्तये राजन् मया समपवर्जिते। हे राजन्, मया द्वौ कपिले गावौ क्रीत्वा, गौः गावौ गावः, गां गावौ गाः, एवं प्रकारेण अस्य शब्दस्य रूपाणि प्रचलन्ति। आकारान्ते स्त्रीलिङ्गं कपिला कपिले कपिलाः। द्वौ कपिले गावौ क्रीत्वा अकीदृशे तौ गावौ ते गावौ आस्तां। तो वत्सले सवत्सा धेनुः, तो दानस्य कृते सवत्सा धेनुरेव प्रशस्ता तत्र ऋषिभिः। अथ च बहुदोहने, तत्र गौः आस्तां, बहुदुग्धं ददाति या सा धेनुः। तो ते च उञ्छवृत्तये राजन्। उञ्छवृत्तिः नाम तत्र यथा वर्णनं कृतमस्ति भगवता वेदव्यासेन, ये च कृषिक्षेत्रेभ्यः तत्र अन्नस्य कणान् चित्वा अन्नस्य कणसञ्चयं कृत्वा स्वकीयं जीवनं यापयन्ति, तादृशाः त्यागशालिनः ये ब्राह्मणाः साधवः वा भवन्ति ते च उञ्छवृत्तिजनाः इति उच्यन्ते। तादृशे
तादृशाय त्यागशालिने ब्राह्मणाय ते गावौ मया समपवर्जिते प्रदत्ते इति भावः। इहाद्य वै गृहीत्वा तत् प्रयच्छे द्विगुणं फलम् एकस्याः पुरुषव्याघ्रः कः शुद्धः कोत्र दोषवान्। तो अहम एकस्याः धेनोः फलं स्वीकृत्य इदानीं द्वयोः धेन्वोः तत्फलं दानस्य यत् फलं प्राप्यते तत् फलं द्विगुणम् अहं तस्मै दातुम् इच्छामि, तर्हि सः न स्वीकरोति। एकस्याः एकस्याः धेनोः दानस्य फलस्य अपेक्षया फलं स्वीकृत्य अहं द्वयोः धेन्वोः दानस्य फलं दातुम् इच्छामि, तर्हि हे राजन् भवान् एव निर्णयं करोतु, अत्र कः शुद्धः अर्थात् निर्दोषः अस्ति, कोत्र दोषवान्, कश्च दोषयुक्तः इति आवयोः। एवं प्रकारेण अनन्तरं विरूप वदति, हे राजन् एवं विवादं कुर्वन्तौ त्वाम् इह अभ्यागतौ आवां त्वमेव आवयोः समाधानं कुरु इति। राजोवाच दीयमानं न गृह्णासि ऋणं कस्मात् त्वमद्य वै। तो राजा वदति विकृतं भवते यदि एषः ददाति तर्हि भवान् दीयमानम् एतद् ऋणं यद् भवता पूर्वं गृहीतं तर्हि तत् किमर्थं न गृह्णाति, कस्मात् त्वं न गृह्णासि ऋणं, भवता गृह्णीयम् एव। तो विकृत उवाच दीयतामित्यनेनोक्तं ददानीति तथा मया नायं मे धारयत्यत्र गम्यतां यत्र वाञ्छसि। दीयताम् इति अनेन उक्तम्, अनेन पूर्वं याचितं दीयताम् इति उक्तम्, अथ च ददानि इति तथा मया, अस्तु अहं ददानि अहं ददामि इति मया उक्तं, तर्हि नायं मे धारयत्यत्र, एषः उक्तवान् अहं दत्तवान् अयं मे किमपि न धारयति, अहमेव वदामि एषः मम ऋणं न धारयति न स्वीकरोति, अतः राजन् भवान् गम्यतां यत्र भवान् गन्तुम् इच्छसि तत्र गच्छ इति। विरूपस्य प्रत्यर्पणम्। राजोवाच ददतोऽस्य न गृह्णासि विषमं प्रतिभाति मे दण्ड्यो हि त्वं मम मतो नास्त्यत्र खलु संशयः। ददतः अत्र शत्रुप्रत्ययस्य षष्ठ्याम् एकवचने अस्य ददतः किमर्थं न गृह्णासि, भवान् न गृह्णासि, सः दातुं समुत्सुकः अस्ति, अतः अत्र एतत् सर्वमपि मह्यं विषमं प्रतिभाति, समीचीनं न प्रतिभाति, अतः भवान् न गृह्णाति चेत् भवान् दण्ड्यः, मम मतानुसारं भवान् एव दण्डनीयः अस्ति, अत्र संशयः नास्ति खलु। ब्राह्मणस्य पुनः कथनम्। एवं प्रकारेण विकृत विरूपौ दान प्रतिदानमिति विषयम् अधिकृत्य राज्ञः पुरतः मिथ्या विवादं प्रदर्शयतः एको वदति भवान् मम गृह्णातु, अपरो वदति भवान् मत्तः किमपि ऋणं धनं वा गृह्णातु इति। मयास्य दत्तं राजर्षे ग्रहणीयां तत् कथं पुनः, ग्रहणीयां तत् कथं पुनः। हे राजर्षे, हे राजन्, मया अस्य यत्किमपि ऋणं स्वीकृतम् आसीत् तद् अस्मै दत्तं, तर्हि एतस्य एकवारं मया यदि दत्तं चेत् तर्हि पुनः अथ अहं कथं गृह्णीयाम इति भावः, अर्थात् दत्तस्य पुनः ग्रहणं कथम् इति। एवं तयोर्विवादं निशम्य ब्राह्मणस्तत्र समायाति, कथयति च हे राजन् त्वया द्वयोः कथनं श्रुतमेव तद् मम जप्यस्य फलं ग्रहाण इति। भवन्तः स्मरन्ति एव छात्राः यत् पूर्वं द्वितीयभागे प्रथमभागे च ब्राह्मणराज्ञयोः अपि एतस्मिन् एव विषये दानप्रतिदानविषये एव विवादः जातः आसीत्। तु तत्र पूर्वं राजा उक्तवान् वयं तु दातारः क्षत्रियाः, अहं किमपि स्वीकर्तुं न इच्छामि। ब्राह्मणः वदति अहं तु प्रतिग्रहं न इच्छामि, निवृत्तोऽस्मि प्रतिग्रहात्। तो तौ अपि परस्परं विवादं कुरुतः। राजा अनन्तरं याचते तस्य ब्राह्मणस्य गायत्री जप्यस्य समग्रमपि फलं ब्राह्मणः दातुम् उत्सुकः। अनन्तरं राजा वदति नहि नहि, वयं तु दातारः, वयं कथं गृहीतारः भवेम, नाहं स्वीकरिष्यामि। एतादृशी एव स्थितिः अत्र। स एव ब्राह्मणः यः राजानं वदति स्म राजा न स्वीकृतवान्, अन्ते च स्वीकृतवान्, इदानीमपि न स्वीकृतवान् अस्ति, सः तत्र समायाति।
तो सः ब्राह्मणः किं वदति? श्रुतमेतत्त्वया राजन् अनयोः कथितं द्वयोः प्रतिज्ञातं मया यत्ते तद्ग्रहाणा विचारितं। हे राजन्, त्वया अनयोः विकृत विरूपयोः द्वयोः अपि कथितं सम्यक् प्रकारेण श्रुतमस्ति। इदानीं भवान् सर्वमपि जानाति, तो प्रतिज्ञातं मया यत्ते अहमपि भवतां सर्वेषां सम्भाषणं संवादं श्रुतवान् अस्मि। अतः भवान् अविचारितं विना विचारं कृत्वा मम जप्यस्य समग्रं फलं गृहाण यत् पूर्वं भवता याचितम् आसीत्। राजोवाच यदि तावन्न गृह्णामि ब्राह्मणेनापवर्जितं कथं न लिप्येयमहं दोषेण महाद्य वै। राजा वदति यदि तावत् एतेन ब्राह्मणेन अपवर्जितं प्रदत्तं जप्यस्य फलम् अहं न गृह्णामि चेत् कथम अहम पापेन लिप्तः न भवामि अर्थात निश्चयेन पाप संलिप्तः भवामि इति, अर्थात दोषयुक्तः भवामि। तो ब्राह्मण उवाच ग्रहाण धारयेऽहं ते याचितं ते श्रुतं मया न चेत् गृहीष्यसे राजन् शपिष्ये त्वां न संशयः। हे राजन्, ग्रहाण स्वीकुरु इदं जप्यस्य फलं धारयेऽहं ते, तव अपि धनम् अहं धारयिष्यामि। यत् ते याचितं मया च यत् श्रुतं तद् भवान् गृहाण। यदि भवान् न गृह्णाति न चेत् गृहीष्यसे तर्हि अहं शपिष्ये, त्वां शपिष्ये, अत्रापि संशयः नास्ति। इदानीं ब्राह्मणः क्रुद्धः जातः, तो राजापि भयभीतः। एवम् उपर्युक्तरीत्या विरूप विकृतयोः विवादं श्रुत्वा ब्राह्मणः पुनः राजानं तस्य जप्यस्य फलं स्वीकर्तुं निवेदयति। राजा किं करोति अग्रे तत् पश्यामः। जप्यस्य फलदानं। राजोवाच एष पाणिरपूर्वं भो निक्षेपार्थं प्रसारितः यन्मे धारयसे विप्र तदिदानीं प्रदीयताम्। हे ब्राह्मण, एषः पाणिः अपूर्वं, पाणिः हस्तः, एषः पाणिः अपूर्वं भो, अपूर्वः अस्ति। पूर्वं मया निक्षेपार्थम् एव प्रसारितः। निक्षेपार्थम् अर्थात दानार्थं, धनस्य वा राज्यस्य वा दानार्थमेव अयं हस्तः प्रसारितः अस्ति। यन्मे धारयसे विप्र, हे विप्र, यन् मम त्वं नीतवान् धारितवान् अस्ति तदिदानीं प्रदीयताम्, तदिदानीं भवान् मह्यं ददातु इति। तदा ब्राह्मणः कथयति संहितां जपता यावन् मया कश्चित् गुणः कृतः तत्सर्वं प्रतिगृह्णीष्व यदि किंचित् इहास्ति मे। संहितां वेदादीनां धर्मशास्त्राणां मंत्राणां जपं तत्र पाठं कुर्वता मया, अथ च सावित्री आदि गायत्री आदि मंत्राणां जपं कुर्वता जपता मया यद् किंचिदपि गुणः कृतः, कश्चित् गुणः कृतः, कश्चित् पुण्यः अर्जितः समर्जितः अस्ति मया, तत् सर्वं प्रतिगृह्णीष्व। हे राजन्, भवान् तद् सर्वमपि गृह्णातु। यदि किंचित् इह मम पार्श्वे अस्ति, इह लोके धरातले मम पार्श्वे यत्किमपि पुण्यं पुण्यफलम् अस्ति तत् सर्वं भवान् स्वीकर्तुम् अर्हति इति निवेदयति ब्राह्मणः। एवं ब्राह्मणो राज्ञै निजपुण्यफलं ददाति। निजपुण्यस्य सर्वमपि फलं दत्तवान्। राजा तस्य ब्राह्मणस्य फलं ग्रहीतुं हस्ते जलमादाय प्रतिज्ञां करोति। वयं यदा कदापि पूजा काले प्रातः उत्थाय स्नान समये सर्वत्र अस्माकं भारतीयायां संस्कृतौ संकल्प विधानं वर्तते। वयं किमपि कार्यं कुर्मः तर्हि संकल्पं कुर्मः, तो संकल्पकरणे तत्र हस्ते जलम् आदाय संकल्पः कथं क्रियते? हस्ते वयं जलं स्थापयामः, तत्र पत्रं पुष्पं फलम् अनन्तरं रूप्यकं वा तत्र भवति, अनन्तरं तिलान् यवाञ्च तत्र कुशादिकम् अपि स्थापयामः, किन्तु तत्र सर्वाधिकं महत्त्वं तु जलस्य एव। तो अतः जलं यदि हस्ते नास्ति, अन्यं सर्वमपि अस्ति तर्हि उत्तमं न। यदि सर्वाभावे जलं,
जलेन अपि वयं यदि नित्यक्रियायां केवलं जलेनैव सङ्कल्पं कुर्मः, तो अतः एषः राजा अपि हस्ते जलमादाय जलं स्वीकृत्य प्रतिज्ञां करोति। जलमेतन्निपतितं मम पाणौ द्विजोत्तम, सममस्तु सहैवास्तु प्रतिगृह्णातु वै भवान्। हे ब्राह्मण, जलम एतत् जलं मम पाणौ मम हस्ते निपतितं स्थापितं आगतं प्राप्तं। हे द्विजोत्तम, द्विजेषु उत्तमः यः सः द्विजोत्तमः। एवं प्रकारेण अत्र समासोऽपि ज्ञेयः तत्र भवद्भिः। पाणौ इति सप्तम्याम् एकवचने समम् अस्तु सः एव अस्तु, एतादृश उदात्तभावाः अपि अत्र वर्णिताः सन्ति। मम हस्ते एतद् जलं समागतम् अस्ति हे विप्रर्षे, एतद् सर्वमपि अहं भवतः जप्यस्य पुण्यफलं स्वीकरोमि एतद् जलं हस्ते स्वीकृत्य, परन्तु तथापि भवान् जप्यस्य फलवान् अस्ति, अहमपि तत्र धर्मस्य फलवान् अस्मि, अतः आवयोः द्वयोः अपि सर्वं किं भवतु, समम् समं समानं तुल्यं भवतु, सह एव अस्तु सार्धमेव अस्तु सर्वमपि, कारणं प्रतिगृह्णातु वै भवान्, भवान् अपि मत्पक्षतः किमपि स्वीकरोतु इति। दातुः प्रतिगृहीतुश्च एतादृशः अन्योन्याश्रय भावः, एकस्य अपरं प्रति अयम् एतादृशः उत्तमः उदात्तः समर्पण भावः वस्तुतः दर्शनीयः, चिन्तनीयः, मननीयश्च। यदा राजा एवं वदति तदैव विरूपः कथयति यत् आवां तु कामक्रोधौ न आवां विरूप तत्र विकृतौ, आवां तु युवयोः परीक्षार्थं समुपस्थितौ इति। हे राजन्, भवान् कदाचित् क्रुद्धस्तु न भवति। भवतः क्रोधस्य ब्राह्मणस्य प्रतिदानस्य ग्रहणस्य परीक्षां कर्तुम् आवां कामक्रोधौ रूपं वेशं च परिवर्त्य अत्र समुपस्थितौ। यतोहि तत्र गीतायाम् अपि अत्र महाभारतस्यैव तत्र भीष्मपर्वणः अङ्गमस्ति गीता, तो तत्र लिखितं भगवता वेदव्यासेन एव क्रोधात् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् बुद्धिनाशः, बुद्धिनाशात् प्रणश्यति। तो एवं प्रकारेण क्रोधः उत्तमः न भवति, न करणीयः कदापि क्रोधः। कामक्रोधौ विद्धिनौ त्वाम् आवाभ्यां कारितो भवान् असमेति च यदुक्तं ते समालोकास्तवास्य च। हे राजन, काम क्रोधौ नौ विद्धि, विरूप विकृत नामकौ यौ दौ पुरुषौ आस्तां तौ एव स्वयं तत्र समुपस्थाय वदतः। राजन, आवां तु काम क्रोधौ आस्व इति। आवाभ्यां कारितो भवान्, आवाभ्यां भवान् परीक्षितः, कारितः, आकारितः, आहूतः, अनन्तरं परीक्षितश्च, अपरीक्षायां भवान् उत्तीर्णश्चापि। अनन्तरं समेति च यदुक्तं ते, भवता समेति समम् इति उपरितन श्लोके यदुक्तं ते समालोकास्तवास्य च। लोकाः प्रजाः तव च, तव अर्थात् राज्ञः, अस्य अर्थात् ब्राह्मणस्य च। एषः तत्र तयोः द्वयोः सम्मुखे राजा, अनन्तरं तत्र ब्राह्मणः अपि समागतः आसीत्। तव च अस्य ब्राह्मणस्य च एते लोकाः समानाः इति, समानाः सन्तु इति कथनस्य भावः। अनन्तरं राज्ञः परीक्षा, अनन्तरं विरूप वदति विकृतः किञ्चिदपि न धारयति ममेति। विकृतः मम किञ्चिदपि धनं पुण्यं वा किमपि न धारयति इति स्पष्टीकरणं ददाति। नायं धारयते किञ्चित् जिज्ञासा त्वत्कृते कृता, कालो धर्मस्तथा मृत्युः कामक्रोधौ तथा युवाम्। न अयं मम किंचित् धार्यते, अस्माभिः तु केवलं त्वत्कृते भवतः परीक्षणार्थं जिज्ञासा कृता आसीत्। जिज्ञासा ज्ञातुम् इच्छा इति जिज्ञासा। कालः धर्मः तथा मृत्युः कामक्रोधौ तथा युवाम्। तो अत्र कालः धर्मः मृत्युः कामः क्रोधः तथा युवाम्, युवाम् अर्थात् राजा ब्राह्मणश्च इति। उपर्युक्तानां सम्मुखे त्वं परीक्षितोऽस्ति। हे राजन्, उपर्युक्तानां कालस्य धर्मस्य मृत्योः कामस्य क्रोधस्य तथा च ब्राह्मणस्य सम्मुखे भवान् परीक्षितोऽसि, परीक्षायां समुत्तीर्णोऽपि। इदानीं यत्र गन्तुम् इच्छसि तत्र गच्छ इति।
भवान् यत्किमपि कर्तुम् इच्छति। सर्वमन्योन्यनिकषे निघृष्टं पश्यतस्तव गच्छ लोकाञ्चितान् स्वेन कर्मणा यत्र वाञ्छसि। एतेषां सर्वेषां निकषे सन्निकटे निघृष्टः परीक्षितः तौ पश्यतः तौ पुरस्तादेव। हे राजन, लोकान् गच्छ, जितान् लोकान् स्वेन कर्मणा, भवता स्वेन कर्मणा अर्थात युद्धेन स्वबाहुवीर्येण ये लोकाः जिताः तान् लोकान् भवान् गच्छ यत्र वाञ्छसि, यत्र भवतः इच्छा अस्ति तत्र गच्छ इति। जापकानां गतिः। ये सावित्री मंत्र जापकाः भवन्ति, गायत्री मंत्रस्य जपं कुर्वन्ति, वेद मंत्राणाम् अध्ययनं कुर्वन्ति, तेषां जपं कुर्वन्ति, पाठं कुर्वन्ति, तेषां का गतिः इति अत्र वर्णितम्। अग्रे पुनः सावित्री मंत्र जापकानां संहिता अध्ययन कर्तॄणां च केषु लोकेषु गमनं भवति तद्वर्णितं वर्तते। एवं सोमे तथा वायौ भूम्याकाश शरीरगः सरागस्तत्र वसति गुणास्तेषां समाचरन्। एवं सोमे, सोमे अर्थात चंद्रस्य कृते प्रयुक्तः तत्र आकाशे, वायौ पवने, भूम्यां भूमि आकाश, भूम्याम् आकाशे वा शरीरगः सशरीरं गच्छति तत्र यत्र वाञ्छसि, सरागस्तत्र वसति, रागेण सह सरागः अव्ययीभावसमासः अत्र स्यात्। सरागः तत्र तत्र तेषु तेषु लोकेषु वायौ अपि सः उषितुं शक्नोति। अगुणास्तेषां समाचरन्, तेषाम् उपर्युक्तानां कारकाणां गुणाः समाचरन् इति। अग्रे जापक गतिः। जापकस्य गतिं वर्णयन् भगवान् वेदव्यासो लिखति यत् सावित्री मंत्र जापकः वेद संहिताध्यायी जनः प्रत्यक्ष उपमान अनुमान शब्द इति प्रमाण चतुष्टय रहितः भूत्वा, एतैः प्रमाण चतुष्टयैः रहितः भूत्वा बुभुक्षा पिपासा शोकः मोहः जरा मृत्युः इति षड्भिः लक्षणैश्च विरहितः पंचवायुः, पंचवायु अर्थात वयं तत्र पूजा कालेपि वदामः ओम प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा, प्राण व्यान अपान उदान समान इति एते पंचवायवः। अनन्तरं पंच ज्ञानेन्द्रियः। तो पंच ज्ञानेन्द्रियः अर्थात चक्षुः, नेत्रं, कर्णः, त्वक् इत्यादयः पंच ज्ञानेन्द्रियः। तैश्च पंचभिश्च कर्मेन्द्रियैः, तत्र पाणि, पादः, पायुपस्थादयः उपस्थादिभिः पंच कर्मेन्द्रियैः। मनसा, तो मनसः मनः अपि इंद्रियरूपेण इंद्रियेषु एव तस्य गणना च षोडश विकारैः विमुक्तो भूत्वा कारण स्वरूपं ब्रह्माण्डमतिक्रम्य उपाधिरहितं चैतन्यमात्रं परब्रह्मेति प्रथितमाकाशं प्राप्नोति। एषः जापकः चैतन्यमात्रं परब्रह्म, परे ब्रह्मणि लीनः भवति इति भावः। तो प्रथितम् आकाशं प्राप्नोति, मुक्तो भवति इति भावः। अर्थात सांसारिक मोह मायाभिः विमुक्तः भवति यः एवं प्रकारेण मंत्रं जपति। अग्रे लिखति चतुर्भिर्लक्षणैर्हीनं तथा षड्भिः पुरुषं समतिक्रम्य आकाशं प्रतिपद्यते। पूर्वोक्त या व्याख्या तत्र भवद्भिः श्रुता तस्याः एव भावः अस्मिन् श्लोके वर्णितः अस्ति। अर्थात चतुर्भिः लक्षणैः प्रत्यक्ष अनुमानादिभिः लक्षणैर्हीनः, षड्भिः तत्र षोडशैः, तत्र पंच षड्भिः षोडशैः अर्थात पंच ज्ञानेन्द्रियाणि, पंच कर्मेन्द्रियाणि, पंच अग्नयः पृथिवी जल तेज वायु आकाशादयः एवं प्रकारेण पंचदश, मनः तत्र एकः तमपि सम्मेल्य अथ च पंचवायवः। एतत् सर्वं तो पुरुषं समतिक्रम्य एवं प्रकारेण एतादृशः जनः एतैः विरहितः भूत्वा समतिक्रम्य और आकाशं प्रतिपद्यते, आकाशं प्रति गच्छति। अर्थात तस्य उपरि तस्य गतिर् अत्र सामान्या गतिर्न। जापकस्य ब्रह्मलोकगमनम्। एवं शान्तिपर्वणः मोक्षधर्मपर्वणि
द्विनवत्यधिकशततमेऽध्याये भीष्मयुधिष्ठिरसंवादे अन्तिमे श्लोके च भीष्मो वदति यत् एवमेषा महाराज जापकस्य गतिर्यथा एतत्ते सर्वमाख्यातं किं भूयः श्रोतुमिच्छति। वस्तुतः आरम्भतः एव अत्र भीमयुधिष्ठिरयोः एव संवादः प्रचलति। भीष्मपितामहः युधिष्ठिरं प्रबोधयितुं भिन्न भिन्न उदाहरणानां प्रयोगं करोति। तस्मिन् एव क्रमे राज्ञा कथं वर्तितव्यम् इति, यथा तत्र काव्यप्रकाशे आचार्येण मम्मटेन प्रोक्तं रामादिवत् प्रवर्तितव्यम् इति, तो तद्वदेव सः युधिष्ठिरं संबोधयति, प्रबोधयति यत् त्वया कथं लोके वर्तितव्यम् इति। तो सः कथति एवं प्रकारेण मया अस्मिन् अध्याये यत् त्वया पृष्टम् आसीत् तत् सर्वं कालमृत्युयमानां ब्राह्मणेन सह विवादः सम्यक् रूपेण वर्णितः। एवमेषा महाराज जापकस्य गतिर्यथा। अनन्तरं त्वया पृष्टं जापकस्य का गतिर्भवेत्, तो मया जापकस्य गतिरपि वर्णिता अस्ति उपरितन श्लोकेषु। एतत्ते सर्वमाख्यातम्, एतत् सर्वमपि मया आख्यातं वर्णितं भवतः पुरस्तात्, किं भूयः श्रोतुमिच्छति। इदानीम् अतः परं भो युधिष्ठिर भवान् किं श्रोतुम् इच्छति इति। अतः परं भवतः का इच्छा श्रोतुं, किं भवान् इच्छति इति। एवं प्रकारेण भवद्भिः शान्तिपर्वणः अत्र मोक्षधर्मपर्वणि 92अधिकशततमः अध्यायः 3 भागेषु पठितः। अहं चिन्तयामि नूनमेव भवन्तः महाभारतस्य तत्र अध्यायेऽस्मिन् वर्णितेन गायत्री मंत्र महत्वेन परिचिताः संजाताः। मंत्रजापकानां संहिता पाठकानां च का गतिर्भवति, ते ब्रह्मलोकं गच्छन्ति प्राप्नुवन्ति इत्यपि भवद्भिः ज्ञातमेव। अतः अहं चिन्तयामि नूनमेव भवन्तः सर्वे महाभारतं शान्तिपर्व च पठितुं प्रेरिताः भविष्यन्ति इति। नमो नमः। भवेत् तावत् शुभम्।